अपवित्रः पवित्रो वा सर्वावस्थाम् गतोऽपि वा यस्मरे पुण्डलीकाक्षम् स बाह्याभ्यन्तर शुचिः आचमनम् ओम् अमृतो हस्तरणमसि स्वाहा ओम् मृतापिधानमसि स्वाहा ॐ सत्यम् यशत् श्रीर्मयि श्रीः श्रयताम् स्वाहा शिखाबन्धनम् ओम् चिद्रूहि महामाये दिव्यतेजः समन्विते शिखामध्ये तेजो वृद्धिम् कुरुस्व मे प्राणायामः ओम् भुः ॐ भुवः ओम् ओम स्वः ॐ ओम मह जन ॐ तप ॐ सत्यम् ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य